पद्मावती आम् भागवतस्य श्लोकं वदतु एकं श्लोकम् धर्मः प्रोज्झितकैतवोऽत्र परमो निर्मत्सराणां सतं वेद्यं वास्तवमत्र वास्तु शिवदं तपत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते प्रकृतिभिः शुश्रूषुभिस्तत्क्षणात् निगम निगमकल्पतरोर्गलितं फलं शुकं खादमृतं द्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिकाः भुवि भावुकाः। अत्र कः अलङ्कारः? न जानामि। कः अलङ्कारः वर्तते? मरियान्ना हरि ओम्। हरे नमः। कः अलङ्कारः वर्तते अत्र? Что? रूपका maybe no. तत्र आरम्भे निगमकल्पतरोः इति वर्तते। निगमः एव कल्पतरुः, निगमकल्पतरुः, तस्य निगमकल्पतरोः। ज्ञातं वा? निगमकल्पतरोः। निगमः नाम कः? निगमः नाम वेदः। वेद अत्र वेदः एव कल्पतरुः इति रूपकालङ्कारः। विषय्यवेदतादृप्यरञ्जनं विषयस्य यत् रूपकम् इति वर्तते रूपकालङ्कारः। अतः निगमः एव कल्पतरुः, निगमकल्पतरुः, तस्य निगमकल्पतरोः। कल्पतरुः इत्यस्य अर्थः कः? कल्पवृक्षः। कल्पवृक्षः स्वर्गे कल्पतरुः वर्तते। ज्ञातं वा? कल्पतरुः इति कुतः तस्य नामधेयम्? कल्पतरुः इति कुतः? मरियान्ना, कल्पतरुः इति कुतः तस्य नाम? कुतः? यद्यद् अस्माभिः प्रार्थ्यते, यद्यद् अस्माभिः प्रार्थ्यते तत्सर्वं ददाति। अतः तस्य कल्पतरुः इति नामधेयं भवति। ज्ञातं वा? तत्र विग्रहवाक्यं कथं? कल्पितं। ज्ञातं वा? कल्पितम्। अस्माभिः अस्माकं मनसि यद्यत् सङ्कल्पितं तत् तरति, वितरति इति कल्पतरुः। ज्ञातं वा? कल्पितम्। अस्माकं मनसि यद्यत् सङ्कल्पितं, मम पुत्रः भवेत्, पुत्री भवेत्, मम गृहं भवेत्, धनं भवेत् इति याम् इच्छां वयं प्रकटयामः कल्पवृक्षस्य समीपं गत्वा तत्सर्वं कल्पितं, यद्यदस्माकं मनसि सङ्कल्पितं तत्सर्वं तरति, वितरति, ददाति। वितरति इत्यस्य ददाति। अतः कल्पतरुः। कल्पतरुः। अत्र वेदः एव कल्पतरुः तदुक्तम्। अतः वेदस्य अध्ययनं यदि क्रियते, वेदः यदि अस्माभिः पठ्यते, वेदस्य पारायणं यदि क्रियते, वेदार्थः यदि प्रतिपाद्यते, तर्हि अनेन वेदार्थप्रतिपादनेन मम इदं वस्तु भवेत्, इदम् इष्टं लभ्येत इति यदि प्रार्थनां कृत्वा वेदार्थं यदि ब्रूमः, वेदस्य पारायणं कुर्मः, तर्हि तत्सर्वं तत्क्षणादेव भवति। कार्येर्या यजेत वृष्टिकामः स्वर्गकामः यजेत इति वर्तते। अतः यद्यत् कल्पितं सङ्कल्पितं तत्सर्वं वितरति इति कल्पतरुः। कल्पवृक्षः यथा स्वर्गे वर्तते तथैव वेदः अपि अस्माकं यद्यदिष्टं वर्तते तत्सर्वं प्रददाति।
अतः वेदः एव कल्पतरुः निगमकल्पतरोर्गलितं फलम् इति उक्तम्। अतः निगमः एव कल्पतरुः भवति इति अभिप्रायेण तत्र रूपकालङ्कारः प्रदर्शितः। इदानीं समासोक्त्यलङ्कारः। समासोक्तिः परिस्फूर्तिः प्रस्तुते अप्रस्तुतस्य चेत् अयमैन्द्रियमुखं पश्य रक्तश्चुम्बति चन्द्रमाः। अत्र समासोक्ति अलङ्कारः। प्रस्तुतः प्रस्तुतं किं भवति? उपमेयं भवति। अप्रस्तुतं किं भवति? उपमानं भवति। एवञ्च सर्वत्रापि अस्माभिः प्रस्तुतम् उपवर्ण्यते। प्रस्तुतम् उपवर्ण्यते, अतः तदुपमेयं भवति। एवञ्च प्रस्तुते वृत्तान्ते वर्ण्यमाने सति प्रस्तुते वृत्तान्ते वर्ण्यमाने सति when that we are explaining the where from the description of the relevant object, when we are explaining the relevant object prastute varnyamane विशेषण साम्यात् अप्रस्तुतस्य वृत्तान्तस्य परिस्फूर्तिः भवेत् चेत् यद्यपि अप्रस्तुतवृत्तान्तं न वयं ब्रूमः, परन्तु प्रस्तुते वृत्तान्ते वर्ण्यमाने सति अस्माकं मनसि झटिति अप्रस्तुतस्य वृत्तान्तस्य परिस्फूर्तिः भवति, प्रतीतिः भवति, ज्ञानं भवति। एवं चेत् समासोक्ति अलङ्कारः समासोक्ति अलङ्कारः इति उच्यते। अतः अत्र उच्यते परिस्फूर्तिः इति उच्यते। तत्र कारणं किं वर्तते इत्यादिकं न आलोचनीयम् अस्माभिः। सहृदयानां मनसि झटिति आगच्छति, तावदेव। कुत्र? अयमैन्द्रियमुखं पश्य रक्तश्चुम्बति चन्द्रमाः इति वर्तते। रात्रिकाले आकाशे चन्द्रः उदितः। उदयकाले चन्द्रः रक्तवर्णयुक्तो भवति। एवञ्च अयं रक्तः चन्द्रमाः। कथं वर्तते चन्द्रमाः? चन्द्रमाः चन्द्रमस् शब्दः। चन्द्रमाः चन्द्रमसौ चन्द्रमसः इति। अयं चन्द्रमाः कथं वर्तते? रक्तवर्णयुक्तः। Now he is he is red. When the Chandra, that moon is rising, and that time, in that period, Chandra seems like a red in the varna. Okay? Raktavarnah bhavati. Anantaram saha kiं करोति? प्राच्यां दिशि सः उदेति। East. He rises in the east. Okay? प्राच्यां दिशि सः उदेति। कः? चन्द्रमाः। तत् कविः कथं वदति इदानीम् इति चेत् रक्तवर्णः रक्तः अयं चन्द्रमाः ऐन्द्रियमुखं चुम्बति। ऐन्द्रियमुखं नाम किम्? इन्द्रः। इन्द्रस्य सम्बन्धिनी दिक् का? ऐन्द्री, पूर्वदिक्। पूर्वदिक् अभिमानी कः? इन्द्रः। अतः ऐन्द्रियमुखं नाम इन्द्रसम्बद्धं, इन्द्रसम्बद्धा दिक् पूर्वदिक् भवति। पूर्वदिशः मुखम्, अग्रभागं मुखम् अयं चन्द्रमाः रक्तः चन्द्रमाः रक्तवर्णयुक्तः अयं चन्द्रमाः चुम्बति। चुम्बति इत्यस्य अर्थः कः? स्पर्शनं करोति इत्यर्थः। अर्थात् अत्र किमुच्यते? रक्तवर्णयुक्तः अयं चन्द्रमाः रात्रौ पूर्वदिशि सः उदेति, उदयं प्राप्नोति। अयम् अर्थः उक्तः। परन्तु कविः अत्र किं कृतवान्? एवमेव न उपवर्णितवान्। पूर्वदिशि
चन्द्रः उदयं प्राप्नोति इति यदि उच्यते तर्हि अस्माकं मनसि अन्यः अर्थः नैव स्फुरति। परन्तु अत्र कविः किं कृतवान्? रक्तश्चन्द्रमाः इति उक्तम्। रक्तः इत्यस्य अर्थद्वयं वर्तते। अनुरक्तः इत्यर्थः भवति, रक्तः इत्यस्य रक्तवर्णयुक्तः इत्यर्थः भवति। एवञ्च चन्द्रमाः चन्द्रमाः चन्द्रमसौ चन्द्रमसः चन्द्रमाः इति शब्दः पुल्लिङ्गे वर्तते। एवञ्च रक्तः चन्द्रमाः इत्यनेन अस्माकं मनसि किं भवति? कश्चन स्त्रियाम् अनुरक्तः कश्चन पुरुषः इत्यर्थः। ज्ञातं वा? न रक्तः ज्ञातं। चन्द्रमाः इत्यस्य अर्थः कः? चन्द्रमाः इति पुल्लिङ्गशब्दः। पुल्लिङ्गशब्दः। रक्तः इत्यस्य रक्तवर्णयुक्तः इति एकः अर्थः, चन्द्रम् अन्वेति। पुनः अन्यः अर्थः कः? रक्तः नाम अनुरक्तः इत्यर्थः। एवञ्च चन्द्रमाः इति शब्दस्य श्रवणेन कश्चन पुरुषः इति ज्ञायते। कीदृशः सः पुरुषः? रक्तः पुरुषः। रक्तः नाम अनुरक्तः पुरुषः। कस्याम् अनुरक्तः? प्रेयसी वर्तते, प्रियतमा वर्तते, प्रियतमायाम् अनुरक्तः कश्चन पुरुषः ऐन्द्रीमुखं चुम्बति। ऐन्द्रीमुखम् इति ऐन्द्री इति शब्दः स्त्रीलिङ्गे वर्तते। ऐन्द्री इन्द्रस्य इयम् ऐन्द्री। ऐन्द्री शब्दस्य स्त्रीलिङ्गे विद्यमानत्वात् ऐन्द्री शब्दः ऐन्द्री शब्दः किम् अस्माकं वदति? स्त्री इत्यर्थं द्योतयति। अतः ऐन्द्रीमुखम् इत्यनेन किं ज्ञायते? स्त्रीमुखम् इति ज्ञायते। एवञ्च कश्चन प्रियतमायाम् अनुरक्तपुरुषः स्वकीयायाः प्रियतमायाः मुखम् इति शब्दः वर्तते। मुखम् इत्यस्य तत्र अग्रभागः इत्यर्थः। अत्र मुखम् इत्यस्य वदनम् इत्यर्थः। एवञ्च मुखशब्देन वदनम् इत्यर्थः ज्ञायते। यतः मुखशब्दस्य वदनम् इत्यर्थः वर्तते एव, अतः स्त्रीमुखं चुम्बति इति वर्तते। स्पर्शनं करोति इति एकः अर्थः, चुम्बनं करोति इति अपरः अर्थः। एवञ्च प्रस्तुते वृत्तान्ते वर्ण्यमाने सति अप्रस्तुतस्य वृत्तान्तस्य परिस्फूर्तिः अत्र भवति। अप्रस्तुतवृत्तान्तः कः? कामुकवृत्तान्तः। कश्चन कामुकः पुरुषः स्वकीयायाः स्त्रियः मुखं सः चुम्बति इति अर्थः। झटिति अस्माकं स्फूर्तिः परिस्फूर्तिः भवति, तस्य प्रतीतिः भवति। अतः अत्र समासोक्तिः अलङ्कारः। ज्ञातं वा? तदेव उच्यते। समासोक्तिः इति कथम् इत्यस्य समासेन उक्तिः समासोक्तिः। समासेन नाम दीर्घरूपेण मया यथा इदानीं वर्णनं कृतं तथा दीर्घरूपेण अत्र किं किं भवति, कस्य शब्दस्य कः अर्थः इत्यादिकम् अत्र न उच्यते। संक्षेपेण प्रस्तुत अप्रस्तुतयोः उक्तिः अत्र वर्तते। रक्तः इति शब्दप्रयुक्तः, चुम्बति इति शब्दप्रयुक्तः, चन्द्रमाः इति पुल्लिङ्गशब्दप्रयुक्तः, ऐन्द्रीमुखम् इति मुखम् इति वर्तते। ऐन्द्रीमुखम् इत्यनेन स्त्रीमुखम् इत्यर्थः द्योत्यते। एवञ्च प्रस्तुत अप्रस्तुतयोः उक्तिः संक्षेपेण अत्र उक्ता वर्तते। अतः अत्र समासोक्तिः अलङ्कारः। एवञ्च समासोक्तिः इति अन्वर्था संज्ञा। अयं रक्तः, इदानीं तस्य अर्थः अत्र संस्कृतभाषायां लिख्यते। अयं रक्तः चन्द्रमाः ऐन्द्रियाः प्राचीदिशः मुखं प्रारम्भभागम् अग्रभागं चुम्बति स्पृशति। पश्य, सी देर्, पश्य इति उदाहरणम्।
अत्र चन्द्रोदयवर्णने प्रस्तुते सति रक्तादिविशेषणसाम्यात् रक्तः इति विशेषणं यद् रक्तः इति विशेषणं पुरुषं प्रत्यपि अन्वेति, अनन्तरं रक्तः इति चन्द्रं प्रत्यपि अन्वेति, अन्वयं प्राप्नोति। अतः रक्तः तदेव उच्यते। अत्र रक्तशब्दस्य श्लेषेण रक्तशब्दस्य एकः अर्थः लोहितः, अपरः अर्थः अनुरक्तः इति लोहित अनुरक्तसाधारण्यात् श्लेषेण एवं मुखशब्दस्यापि प्रारम्भ प्राग् अग्रभागः इति अर्थः वर्तते, वदनम् इत्यपि अर्थः वर्तते, एवञ्च प्रारम्भवदनसाधारण्यात् चुम्बति इति शब्दस्यापि संस्पर्श वदनसंयोग इति अर्थद्वये अयं शब्दः प्रयुक्तो भवति। अतः संयोगस्य साधारण्यात् चन्द्रमः इत्यत्र शब्दगतपुल्लिङ्गेन, ऐन्द्री इत्यत्र शब्दगतस्त्रीलिङ्गेन तत्प्रतिपाद्य इन्द्रसम्बन्धित्वेन च ऐन्द्री इन्द्रसम्बन्धित्वेन च परवनितासक्तकामुकवृत्तान्तः प्रतीयते। ज्ञातं वा? आचार्य अत्र स्वारस्यं नैव, अत्र पद्मावती अत्र एकं स्वारस्यं किं नाम प्राचीमुखं चुम्बति, ज्ञातं? प्राचीमुखं चुम्बति इति कथनादपि ऐन्द्रीमुखं चुम्बति इति शब्दः अत्यन्तं साधु भवति। यदि ऐन्द्रीमुखम् इत्यस्य अर्थः कः? इन्द्रसम्बन्धिनी दिक् ऐन्द्री भवति, अर्थात् प्राची दिक् इत्येव अर्थः। परन्तु प्राची दिक् इति कथनादपि ऐन्द्री दिक् इति कथने वैशिष्ट्यं वर्तते। कुतः? इन्द्रः किं कृतवान्? ऐन्द्री नाम इन्द्रस्य इयं दिक् ऐन्द्री प्राची दिक् एव, परन्तु इन्द्रशब्दस्य प्रयोगेन इन्द्रः अहल्यायाः मुखं चुम्बितवान्। इन्द्रः गौतमपत्न्याः अहल्यायाः मुखं चुम्बितवान्। अतः ऐन्द्रीमुखम् इति कथनेन अस्माकं किं भवति? ऐन्द्रीमुखम् अर्थात् इन्द्रस्य वृत्तान्तः अत्र स्मर्यते। अतः किं भवति? अत्र ऐन्द्रीमुखं तत्र चुम्बति शब्दस्य प्रयोगेन स्पर्शनं करोति, वदनसंयोगं करोति इति उभयार्थः अत्र द्योत्यते। अतः अत्र प्रतीतः अर्थः प्रस्तुतमेव चन्द्रोदयवृत्तान्तम् उपस्करोति। अतः अप्रस्तुतवृत्तान्तः प्रस्तुतवृत्तान्तम् उपस्करोति, अर्थात् अलङ्करोति। अतः इति समासोक्तिः अलङ्कारः। अत्र किमुच्यते? अर्थद्वयबोधकशब्दानां प्रयोगे सति अर्थद्वयबोधक बहूनां शब्दानाम् एकत्र प्रयोगे सति यद्यपि अपरः अर्थः परिस्फूर्तिः भवति, अपरः अर्थः अत्र द्योत्यते, परन्तु सर्वत्र अलङ्कारः न भवति। यत्र प्रस्तुते वृत्तान्ते वर्ण्यमाने सति अप्रस्तुतस्य वृत्तान्तस्य परिस्फूर्तिः भवति। परिस्फूर्त्यनन्तरम् अस्माकं मनसि यदि आनन्दः भवति तर्हि एव समासोक्तिः अलङ्कारः भवति। अन्यथा किं भवति? अर्थद्वयम् अत्र आगच्छति इत्येव श्लेषालङ्कारः भवति, तावदेव अर्थश्लेषः इति भवति। अतः समासोक्तिः अलङ्कारः तत्रैव भवति यत्र अप्रस्तुतवृत्तान्तस्य वर्णनेन प्रस्तुतवृत्तान्तस्य अलङ्करणं भवति, तत्रैव समासोक्तिः अलङ्कारः। एवञ्च समासोक्तौ
अप्रस्तुतव्यवहारसमारोपः भवति अत्र। रूपकालङ्कारे किं क्रियते? रूपकालङ्कारेपि उपमान उपमेयोः तादात्म्यम् उपवर्ण्यते। अत्रापि प्रस्तुताप्रस्तुतवृत्तान्तयोः किञ्चित् तादात्म्यं दृश्यते, परन्तु अनयोरलङ्कारयोर्मध्ये भेदः कः इति चेत् अत्र समासोक्ति अलङ्कारमध्ये उपमेये उपमानस्य अभेदः न क्रियते। समासोक्ति अलङ्कारे उपमेये उपमेयवृत्तान्ते उपमानवृत्तान्तस्य आरोपः क्रियते, समारोपः क्रियते। आचार्य, मुखं चन्द्रः, पश्यतु, मुखं चन्द्रः इति रूपकालङ्कारस्य उदाहरणं। तत्र किं क्रियते? मुखम् इति उपमेयः, चन्द्रः इति उपमानम्। एवञ्च उपमेये साक्षात् उपमानस्य अभेदः अथवा आरोपः क्रियते, परन्तु अत्र न। वृत्तान्तस्य उपमेयवृत्तान्ते उपमानवृत्तान्तस्य आरोपः यदि क्रियते तर्हि समासोक्तिः अलङ्कारः। उपमेये उपमानगतधर्माणां यदि आरोपः क्रियते तर्हि रूपकालङ्कारः। इदानीं प्रश्नं करोतु। आचार्य, श्लेषे तत्र उपमान उपमेयौ नास्तः श्लेषालङ्कारे। श्लेष एतस्मिन् अलङ्कारेपि उपमेयवृत्तान्तः वर्तते, उपमानवृत्तान्तः वर्तते, परन्तु उपमानवृत्तान्तः पूर्णरूपेण न कथ्यते, अत्र सूच्यते, द्योत्यते, न प्रतिपाद्यते, शब्देन न प्रतिपाद्यते। अत्र किं पुरुषः इति शब्दः वर्तते वा? ऐन्द्रीमुखम् इत्यत्र स्त्रीमुखम् इति वर्तते वा? नास्ति। ऐन्द्री इति स्त्रीलिङ्गशब्दः वर्तते, चन्द्रमाः इति पुल्लिङ्गशब्दः वर्तते। तेन किं भवति? द्योत्यते, सूच्यते। तेन अप्रस्तुतस्य वृत्तान्तस्य अस्माकं मनसि झटिति परिस्फूर्तिः भवति। अतः अत्र समासोक्तिः अलङ्कारः इति उच्यते। तदेव अत्र उच्यते, वेर् from the description of the relevant object, the picture of a non-relevant incident, that is aprastuta vrittanta, is suggested by the force of adjectives. कथम अप्रस्तुतस्य वृत्तान्तस्य परिस्फूर्तिः भवति इत्यस्य by the force of adjectives that are applicable to both. Here rakta, chumbati, mukham, these are the three shabdas are here. Both the figure of speech is samasokti alankara. Samasena uktihi samasoktihi. That means whatever here told, whatever here said, that is briefly said, telling briefly, that is samasokti alankara. Here two incidents are conveyed while only one is expressly described. Okay, that prastuta vrittanta is described by the shabdas only. Directly the words explain the meaning of prastuta vrittanta only. The words are directly not expressing the aprastuta vrittanta. Yes. So look here, the example, in the example, Pashya, that means look, the yonder moon is kissing the face of the eastern quarter. It is the example. Here, in the context, the rising moon, the rising moon illuminating the eastern quadrant is described. So it is described by the words only.
But by the force of the adjectives, that is adjective one, that is rakta, which means red, and also a lover, anurakta, a lover. The word mukha, which means beginning or front portion, and the face. The word chumbati, which applies to both touching and kissing. And by virtue of the masculine gender in Chandramaha and the feminine gender in Aindri, and its meaning Indrasya iyam, belonging to Indra, the non-relevant incident of a lover kissing the face of a woman belonging to another is suggested. So this suggested idea, again, what it does? What is the help from that suggested idea? This suggested idea again beautifies the expressed idea, and hence this is Samasokti Alankara. In Rupaka Alankara, what is the difference between Rupaka and Samasokti? In Rupaka, the quality of a non-relevant object is ascribed to the relevant object. Aprastuta Rupa Samaropaha, Aprastuta Dharma Samaropaha, Tatra. While in Samasokti Alankara, the picture of a non-relevant incident is ascribed to the relevant incident. So, aprastuta vrittantasya prastuta vrittante samaropaha kriyate tatra samasoktihi alankaraha iti uchyate. Aparam udaharanam evam vartate. Vyavalgat kuchabharamaakulakacham vyalola haravali प्रेंखत कुंडल शोभि गंडयुगलम प्रस्वेदि वक्त्रंबुजम शश्वद्दत्त करग्रहा कर प्रहारमधिक श्वासम रसादेतया यस्मात् कंदुक सादरम सुभगया संसेव्यसे तत्कृति. ज्ञातं वा? श्लोकस्य नैव ज्ञातम्. एवं व्यावल्गत्कुचभारमाकुलकचं व्यालोलहारावलि प्रेङ्कत्कुण्डलशोभिगण्डयुगलं प्रस्वेदि वक्त्राम्बुजम् शश्वद्दत्तकरप्रहारमधिकश्वासं रसादेतया यस्मात् कन्दुकसादनं सुभगया संसेव्यसे तत्कृति. इदानीं किमुच्यते? यस्मात् हे कंदुका. Hey Kanduka. Kanduka means what? Kanduka means ball. Ball. Yeah. Ball. Ball. Playing ball. Yes. So, Kavi, the poet, is describing the Kandukas. Kanduka means ball. He is telling, hey, this ball. So it is this ball. I am Kandukaha. Atyantam kriti. Okay? Tat kriti. Tat kriti nama punyam kritavan. I am Kandukaha. Tat kriti. Kutaha evam uchyate iti chet eka naika किं करोति? एका नायिका कन्दुकेन साकं क्रीडां करोति. कन्दुकं गृहीत्वा, हस्ते कन्दुकं गृहीत्वा उपरि निक्षिप्य कन्दुकस्य ग्रहणं परिग्रहणं
पुनः उपरि प्रक्षेपणम् इत्यादिरूपेण कन्दुकं स्वीकृत्य सा नायिका क्रीडां करोति। तदानीं कविः वर्ण्यते, ए कन्दुका, you are the person, but Kanduka means that is ball. That is not a person, okay? But he says, hey Kanduka, really that you are what you are? You are Punyavan, because this Naika is having you with all love. Okay? He says, व्यावल्गत कुचभारमाकुल कचम। इदानीं किं भवति? कन्दुकस्य क्रीडा समये किं भवति? व्यावल्गत कुचभारम, कुचयोः पुनः चाञ्चल्यं भवति। ज्ञातं वा? एकम्। अनन्तरम् आकुलकचम्। कचः नाम केशः। केशाः विस्तारिताः भवन्ति, इतस्ततः गच्छन्त्यः भवन्ति केशाः, गच्छन्तः भवन्ति केशाः। अतः आकुलकचम्। व्यावल्गत कुचभारम्, व्यालोल हारावली। हारः धृतः वर्तते। पुनः पुनः कन्दुकस्य प्रक्षेपणं, पुनः इतः तावत्पर्यन्तं धावनम् इत्यादि समये तत्र हारः किं भवति? इतस्ततः चलति हारः। अतः व्यालोल हारावली, हाराणाम् आवलिः व्यालोलः। विशेषरूपेण हारावली किं भवति? चाञ्चल्ययुक्तं भवति। अनन्तरं प्रेङ्खत् कुण्डलशोभि गण्डयुगलम्। गण्डयुगलं नाम हियर द चीक्स। ओके? गण्डयुगलं किं भवति? कुण्डलशोभि गण्डयुगलं। कुण्डलं कुत्र वर्तते? कर्णयोर्मध्ये कुण्डले भवतः। कन्दुकस्य क्रीडनसमये किं भवति? प्रेङ्खत् कुण्डल। इट आल्सो मूव्स। ओके? चाञ्चल्यं कुण्डलेपि, कुण्डलयोः अपि चाञ्चल्यं भवति। तदेव उच्यते। एवञ्च प्रेङ्खत् कुण्डलशोभिगण्डयुगलम्। अनन्तरम् अर्थात् चाञ्चल्ययुक्तयोः कुण्डलयोः संस्पर्शनेन गण्डयुगलम् अत्यन्तं शोभायमानं वर्तते इति उच्यते। अनन्तरं प्रस्वेदि वक्त्राम्बुजम्। वक्त्राम्बुजं तव वक्त्रमेव अम्बुजं नाम पद्म, तव वक्त्रमेव कमलं। तत् कमलं किम् अभूत् इदानीं क्रीडनेन? प्रस्वेदि, स्वेदयुक्तं वर्तते। ज्ञातं वा? अनन्तरं शश्वद्दत्तकरप्रहारं। शश्वद्दत्तकरप्रहारं पुनः पुनः कन्दुकस्य क्रीडनसमये सा किं करोति? शश्वत् पुनः पुनः अनेकवारं किं करोति? ताडनं करोति कन्दुकस्य। ज्ञातं वा? शश्वत् करप्रहारं, करेण प्रहारं करोति। कस्य? कन्दुकस्य। अनन्तरम् अधिकश्वासं, पुनः पुनः श्वासम् अत्यधिकं भवति। श्वासोच्छ्वासः अधिकरूपेण तदानीं भवति। अधिकश्वासं ये रसात् एतया यस्मात् कन्दुक सादरं एतया सुभगया, तत्र अन्वयः। एतादृश सुभगया सुन्दर्या, सुन्दरी वर्तते, सुन्दर्या सादरम् अत्यन्तम् आदरपूर्वकेन हे कन्दुका यस्मात् त्वं संसेव्यसे, सेवितो भवति हे कन्दुका।
भवान् सेवितः वर्तते, स्पृष्टः वर्तते, अतः भवान् एव इदानीं कृतार्थः इति एतावदेव उक्तम्। अप्रस्तुतं किम्? अप्रस्तुतं किं भवति? कन्दुकस्य जागे प्रियतमः भवति। अनेन अनेन अस्य वृत्तान्तस्य वर्णनेन अप्रस्तुतः वृत्तान्तः कः भवति इदानीं? नायिका वृत्तान्तः। कश्च कन्दुका, हे कन्दुका इत्यस्य अर्थः कः? हे कामुका, हे नायका इत्यर्थः। नायकं प्रति वदति, हे नायका इत्युक्त्वा व्यावल्गत्कुजभारमाकुलकचं व्यालोलहारावलि प्रेङ्कत्कुण्डलशोभिगण्डयुगलं प्रस्वेदि वक्त्रम्बुजं शश्वद्दत्तकरप्रहारम् अधिकश्वासं रसाद् एतया यस्मात् कन्दुक इत्यस्य हे कामुका सुभगया एतया सादरं संसेव्यसे तत्कृति। इदानीं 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 तथा उच्यते। अतः इदानीम् अत्र किं भवति? शब्दानां पुनः अर्थद्वयं नास्ति। पूर्वं किं कृतं? रक्तः मुखं चुम्बति इति शब्दानां पुनः अर्थद्वयम् आसीत्। इदानीम् अत्र अर्थद्वयं नास्ति, परन्तु योऽयं व्यापारः, कन्दुकविषये योऽयं व्यापारः उक्तः स एव व्यापारः कामुकवृत्तान्तेऽपि स एव व्यापारः भवति। अतः प्रस्तुते वृत्तान्ते वर्ण्यमाने सति अप्रस्तुतस्य वृत्तान्तस्य सहृदयानां केवलं, सर्वेषां न, सहृदयानां केवलं मनसि परिस्फूर्तिः भवति। अतः अत्र समासोक्तिः अलङ्कारः। ज्ञातं वा? व्यावल्गत्कुचभारमाकुलकचं व्यालोलहारावलि प्रेङ्खत्कुण्डलशोभिगण्डयुगलं प्रस्वेदि वक्त्राम्बुजं शश्वद्दत्तकरप्रहारमधिकश्वासं रसादेतया यस्मात् कन्दुक सादरं सुभगया संसेव्यसे तत्कृति। वृत्तं किम् अत्र? शार्दूलविक्रीडितं। शार्दूलविक्रीडितं, तस्य छन्दसः लक्षणं किम्? छन्दसः तत्र 19 अक्षराणि अत्र वर्तन्ते एकस्मिन् पादे। सूर्याश्वैर्मसजास्ततः सगुरवः शार्दूलविक्रीडितं व्यावल्गत्कुचभारमाकुलकचं व्यालोलहारावली। सूर्या एवं सेम् तथैव भवति, अयमेव रागः तत्रापि भवति। अतः अत्र शार्दूलविक्रीडितम्। अतः अत्र कन्दुकस्य क्रीडा उपवर्ण्यते। अत्र पद्मावती इति एतद् गमनीयम्, एतत् आलोचनीयं। कन्दुकस्य क्रीडा अत्र उपवर्ण्यते। अतः किं कृतं? शार्दूलविक्रीडितं छन्दः। छन्दसाम् आयोजनेऽपि किञ्चित् स्वारस्यं भवेत् इति। अतः शार्दूलविक्रीडितम् इति क्रीडायुक्तं तद्वदेव तदेव छन्दः अत्रापि उपयुक्तं वर्तते। कविः तथा उपवर्ण्यते। ओके, हरये नमः, श्रीकृष्णाय नमः। एतत् सर्वं रष्यन् भाषायां वदतु, मारियान्ना प्रति।